ओम श्री गुरवे नमः। बृहस्पतिसुराचार्यो दयावान् शुभलक्षणः लोकत्रय गुरुः श्रीमान् सर्वज्ञः सर्वकोविदः सर्वेशः सर्वदाभीष्टः सर्वजित् सर्वपूजितः अक्रोधनो मुनिश्रेष्ठो नीतिकर्ता गुरुपिता विश्वात्मा विश्वकर्ता च विश्वयोनिरयोनिजः भूर्भुवः सुवनो चैव भर्ता चैव महाबलः पंचविंशति नामानि पुण्यानि नियतात्मना वसतानंद भवने विष्णुना कीर्तितानि वै यः पठेत् प्रातरुत्थाय प्रयतः सुसमाहितः विपरीतोऽपि भगवान् प्रीतो भवति वै गुरुः यश्शृणोति गुरुस्तोत्रं चिरञ्जीवेन संशयः बृहस्पतिकृता पीडा न कदाचित् भविष्यति इति गुरुस्तोत्रं सम्पूर्णम्। श्री गुरुवे नमो नमः। ओम